ओम श्री गणेशाय नमः। अथ श्री नृसिंहाष्टोत्तर शतनाम स्तोत्रम्। श्री नृसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेव उपेन्द्रश्चाग्निलोचनः रौद्रशौरिर्महावीरः सुविक्रमपराक्रमः हरिकोलाहलश्चक्री विजयश्चायजोऽव्ययः दैत्यान्तकः परब्रह्मा प्यघोरो घोरविक्रमः ज्वालामुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्ष्यः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादष्ट्रायुधः प्राज्ञो हिरण्यकनिषूदनः चण्डकोऽपि सुरारिघ्नः सदार्तिघ्नः सदाशिवः गुणभद्रो महाभद्रो बलभद्र सुभद्रकः करालो विकरालश्च गतायुः सर्वकर्त्रिकः भैरवाणम्बरो दिव्याश्चगम्यः सर्वशत्रुजितः अमोघास्त्रशस्त्रधरः सव्यजूटः सुरेश्वरः सहस्रबाहुरवज्रनखः सर्वसिद्धिर्जनार्दनः अनन्तो भगवान् स्थूलश्चगम्यश्च परावरः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविधारणः अव्ययः परमानन्दः कालजितखगवाहनः भक्तातिवत्सलो व्यक्तः सुव्यक्तः सुलभः शुचिः लोकैकनायकः सर्व शरणागतवत्सलः धीरोधरश्च सर्वज्ञो भीमो भीमपराक्रमः देवप्रियोऽनुतः पूज्यो भवहृतपरमेश्वरः श्रीवत्सवक्षः श्रीवासो विभुः सङ्कर्षणः प्रभुः त्रिविक्रमस्त्रिलोकात्मा कामः सर्वेश्वरेश्वरः विश्वम्भरस्थिराभश्च अच्युतः पुरुषोत्तमः अधोक्षजोक्षयः सेव्यो वनमाली प्रकम्पनः गुरुर्लोकगुरसृष्टा परञ्ज्योतिः परायणः ज्वालाहो बिलमालोला क्रोडाकारञ्जभार्गवः योगनन्दश्चत्रवटः पावनो नवमूर्तयः श्रीनृसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेव उपेन्द्रश्चाग्निलोचनः रौद्रशौरिर्महावीरः सुविक्रमपराक्रमः हरिकोलाहलश्चक्री विजयश्चायजोऽव्ययः दैत्यान्तकः परब्रह्मा प्यघोरो घोरविक्रमः ज्वालामुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्ष्यः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादष्ट्रायुधः प्राज्ञो हिरण्यकनिषूदनः चण्डकोऽपि सुरारिघ्नः सदार्तिघ्नः सदाशिवः गुणभद्रो महाभद्रो बलभद्र सुभद्रकः करालो विकरालश्च गतायुः सर्वकर्त्रिकः भैरवाणम्बरो दिव्याश्चगम्यः सर्वशत्रुजितः अमोघास्त्रशस्त्रधरः सव्यजूटः सुरेश्वरः सहस्रबाहुरवज्रनखः सर्वसिद्धिर्जनार्दनः अनन्तो भगवान् स्थूलश्चगम्यश्च परावरः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविधारणः अव्ययः परमानन्दः कालजितखगवाहनः भक्तातिवत्सलो व्यक्तः सुव्यक्तः सुलभः शुचिः लोकैकनायकः सर्व शरणागतवत्सलः
धीरोधरश्च सर्वज्ञो भीमो भीमपराक्रमः देवप्रियोऽनुतः पूज्यो भवहृतपरमेश्वरः श्रीवत्सवक्षः श्रीवासो विभुः सङ्कर्षणः प्रभुः त्रिविक्रमस्त्रिलोकात्मा कामः सर्वेश्वरेश्वरः विश्वम्भरस्थिराभश्च अच्युतः पुरुषोत्तमः अधोक्षजोक्षयः सेव्यो वनमाली प्रकम्पनः गुरुर्लोकगुरसृष्टा परञ्ज्योतिः परायणः ज्वालाहो बिलमालोल क्रोडाकारञ्जभार्गवः योगनन्दश्चत्रवटः पावनो नवमूर्तयः श्रीनृसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेव उपेन्द्रश्चाग्निलोचनः रौद्रशौरिर्महावीरः सुविक्रमपराक्रमः हरिकोलाहलश्चक्री विजयश्चायजोऽव्ययः दैत्यान्तकः परब्रह्मा प्यघोरो घोरविक्रमः ज्वालामुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्ष्यः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादष्ट्रायुधः प्राज्ञो हिरण्यकनिषूदनः चण्डकोऽपि सुरारिघ्नः सदार्तिघ्नः सदाशिवः गुणभद्रो महाभद्रो बलभद्र सुभद्रकः करालो विकरालश्च गतायुः सर्वकर्त्रिकः भैरवाणम्बरो दिव्याश्चगम्यः सर्वशत्रुजितः अमोघास्त्रशस्त्रधरः सव्यजूटः सुरेश्वरः सहस्रबाहुरवज्रनखः सर्वसिद्धिर्जनार्दनः अनन्तो भगवान् स्थूलश्चगम्यश्च परावरः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविधारणः अव्ययः परमानन्दः कालजितखगवाहनः भक्तातिवत्सलो व्यक्तः सुव्यक्तः सुलभः शुचिः लोकैकनायकः सर्व शरणागतवत्सलः धीरोधरश्च सर्वज्ञो भीमो भीमपराक्रमः देवप्रियोऽनुतः पूज्यो भवहृतपरमेश्वरः श्रीवत्सवक्षः श्रीवासो विभुः सङ्कर्षणः प्रभुः त्रिविक्रमस्त्रिलोकात्मा कामः सर्वेश्वरेश्वरः विश्वम्भरस्थिराभश्च अच्युतः पुरुषोत्तमः अधोक्षजोक्षयः सेव्यो वनमाली प्रकम्पनः गुरुर्लोकगुरसृष्टा परञ्ज्योतिः परायणः ज्वालाहो बिलमालोल क्रोडाकारञ्जभार्गवः योगनन्दश्चत्रवटः पावनो नवमूर्तयः श्रीनृसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेव उपेन्द्रश्चाग्निलोचनः रौद्रशौरिर्महावीरः सुविक्रमपराक्रमः हरिकोलाहलश्चक्री विजयश्चायजोऽव्ययः दैत्यान्तकः परब्रह्मा प्यघोरो घोरविक्रमः ज्वालामुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्ष्यः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादष्ट्रायुधः प्राज्ञो हिरण्यकनिषूदनः चण्डकोऽपि सुरारिघ्नः सदार्तिघ्नः सदाशिवः गुणभद्रो महाभद्रो बलभद्र सुभद्रकः करालो विकरालश्च गतायुः सर्वकर्त्रिकः भैरवाणम्बरो दिव्या
चगम्यः सर्वशत्रुजितः अमोघास्त्रशस्त्रधरः सव्यजूटः सुरेश्वरः सहस्रबाहुरवज्रनखः सर्वसिद्धिर्जनार्दनः अनन्तो भगवान् स्थूलश्चगम्यश्च परावरः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविधारणः अव्ययः परमानन्दः कालजितखगवाहनः भक्तातिवत्सलो व्यक्तः सुव्यक्तः सुलभः शुचिः लोकैकनायकः सर्व शरणागतवत्सलः धीरोधरश्च सर्वज्ञो भीमो भीमपराक्रमः देवप्रियोऽनुतः पूज्यो भवहृतपरमेश्वरः श्रीवत्सवक्षः श्रीवासो विभुः सङ्कर्षणः प्रभुः त्रिविक्रमस्त्रिलोकात्मा कामः सर्वेश्वरेश्वरः विश्वम्भरस्थिराभश्च अच्युतः पुरुषोत्तमः अधोक्षजोक्षयः सेव्यो वनमाली प्रकम्पनः गुरुर्लोकगुरसृष्टा परञ्ज्योतिः परायणः ज्वालाहो बिलमालोल क्रोडाकारञ्जभार्गवः योगनन्दश्चत्रवटः पावनो नवमूर्तयः श्रीनृसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेव उपेन्द्रश्चाग्निलोचनः रौद्रशौरिर्महावीरः सुविक्रमपराक्रमः हरिकोलाहलश्चक्री विजयश्चायजोऽव्ययः दैत्यान्तकः परब्रह्मा प्यघोरो घोरविक्रमः ज्वालामुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्ष्यः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादष्ट्रायुधः प्राज्ञो हिरण्यकनिषूदनः चण्डकोऽपि सुरारिघ्नः सदार्तिघ्नः सदाशिवः गुणभद्रो महाभद्रो बलभद्रसुभद्रकः करालो विकरालश्च गतायुः सर्वकर्त्रिकः भैरवाणम्बरो दिव्यश्चगम्यः सर्वशत्रुजितः अमोघास्त्रशस्त्रधरः सव्यजूटः सुरेश्वरः सहस्रबाहुरवज्रनखः सर्वसिद्धिर्जनार्दनः अनन्तो भगवान् स्थूलश्चगम्यश्च परावरः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविधारणः अव्ययः परमानन्दः कालजितखगवाहनः भक्तातिवत्सलो व्यक्तः सुव्यक्तः सुलभः शुचिः लोकैकनायकः सर्व शरणागतवत्सलः धीरोधरश्च सर्वज्ञो भीमो भीमपराक्रमः देवप्रियोऽनुतः पूज्यो भवहृतपरमेश्वरः श्रीवत्सवक्षः श्रीवासो विभुः सङ्कर्षणः प्रभुः त्रिविक्रमस्त्रिलोकात्मा कामः सर्वेश्वरेश्वरः विश्वम्भरस्थिराभश्च अच्युतः पुरुषोत्तमः अधोक्षजोक्षयः सेव्यो वनमाली प्रकम्पनः गुरुर्लोकगुरसृष्टा परञ्ज्योतिः परायणः ज्वालाहो बिलमालोल क्रोडाकारञ्जभार्गवः योगनन्दश्चत्रवटः पावनो नवमूर्तयः श्रीनृसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेव उपेन्द्रश्चाग्निलोचनः रौद्रशौरिर्महावीरः सुविक्रमपराक्रमः हरिकोलाहलश्चक्री विजयश्चायजोऽव्ययः दैत्यान्तकः परब्रह्मा
प्यघोरो घोरविक्रमः ज्वालामुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्ष्यः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादष्ट्रायुधः प्राज्ञो हिरण्यकनिषूदनः चण्डकोऽपि सुरारिघ्नः सदार्तिघ्नः सदाशिवः गुणभद्रो महाभद्रो बलभद्र सुभद्रकः करालो विकरालश्च गतायुः सर्वकर्त्रिकः भैरवाणम्बरो दिव्याश्चगम्यः सर्वशत्रुजितः अमोघास्त्रशस्त्रधरः सव्यजूटः सुरेश्वरः सहस्रबाहुरवज्रनखः सर्वसिद्धिर्जनार्दनः अनन्तो भगवान् स्थूलश्चगम्यश्च परावरः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविधारणः अव्ययः परमानन्दः कालजितखगवाहनः भक्तातिवत्सलो व्यक्तः सुव्यक्तः सुलभः शुचिः लोकैकनायकः सर्व शरणागतवत्सलः धीरोधरश्च सर्वज्ञो भीमो भीमपराक्रमः देवप्रियोऽनुतः पूज्यो भवहृतपरमेश्वरः श्रीवत्सवक्षः श्रीवासो विभुः सङ्कर्षणः प्रभुः त्रिविक्रमस्त्रिलोकात्मा कामः सर्वेश्वरेश्वरः विश्वम्भरस्थिराभश्च अच्युतः पुरुषोत्तमः अधोक्षजोक्षयः सेव्यो वनमाली प्रकम्पनः गुरुर्लोकगुरसृष्टा परञ्ज्योतिः परायणः ज्वालाहो बिलमालोल क्रोडाकारञ्जभार्गवः योगनन्दश्चत्रवटः पावनो नवमूर्तयः श्रीनृसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेव उपेन्द्रश्चाग्निलोचनः रौद्रशौरिर्महावीरः सुविक्रमपराक्रमः हरिकोलाहलश्चक्री विजयश्चायजोऽव्ययः दैत्यान्तकः परब्रह्मा प्यघोरो घोरविक्रमः ज्वालामुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्ष्यः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादष्ट्रायुधः प्राज्ञो हिरण्यकनिषूदनः चण्डकोऽपि सुरारिघ्नः सदार्तिघ्नः सदाशिवः गुणभद्रो महाभद्रो बलभद्र सुभद्रकः करालो विकरालश्च गतायुः सर्वकर्त्रिकः भैरवाणम्बरो दिव्याश्चगम्यः सर्वशत्रुजितः अमोघास्त्रशस्त्रधरः सव्यजूटः सुरेश्वरः सहस्रबाहुरवज्रनखः सर्वसिद्धिर्जनार्दनः अनन्तो भगवान् स्थूलश्चगम्यश्च परावरः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविधारणः अव्ययः परमानन्दः कालजितखगवाहनः भक्तातिवत्सलो व्यक्तः सुव्यक्तः सुलभः शुचिः लोकैकनायकः सर्व शरणागतवत्सलः धीरोधरश्च सर्वज्ञो भीमो भीमपराक्रमः देवप्रियोऽनुतः पूज्यो भवहृतपरमेश्वरः श्रीवत्सवक्षः श्रीवासो विभुः सङ्कर्षणः प्रभुः त्रिविक्रमस्त्रिलोकात्मा कामः सर्वेश्वरेश्वरः विश्वम्भरस्थिराभश्च अच्युतः पुरुषोत्तमः अधोक्षजोक्षयः सेव्यो वनमाली प्रकम्पनः गुरुर्लोकगुरसृष्टा
परञ्ज्योतिः परायणः ज्वालाहो बिलमालोल क्रोडाकारञ्जभार्गवः योगनन्दश्चत्रवटः पावनो नवमूर्तयः श्रीनृसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेव उपेन्द्रश्चाग्निलोचनः रौद्रशौरिर्महावीरः सुविक्रमपराक्रमः हरिकोलाहलश्चक्री विजयश्चाययोऽव्ययः दैत्यान्तकः परब्रह्मा प्यघोरो घोरविक्रमः ज्वालामुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्ष्यः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादष्ट्रायुधः प्राज्ञो हिरण्यकनिषूदनः चण्डकोऽपि सुरारिघ्नः सदार्तिघ्नः सदाशिवः गुणभद्रो महाभद्रो बलभद्र सुभद्रकः करालो विकरालश्च गतायुः सर्वकर्त्रिकः भैरवाणम्बरो दिव्यश्चगम्यः सर्वशत्रुजितः अमोघास्त्रशस्त्रधरः सव्यजूटः सुरेश्वरः सहस्रबाहुरवज्रनखः सर्वसिद्धिर्जनार्दनः अनन्तो भगवान् स्थूलश्चगम्यश्च परावरः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविधारणः अव्ययः परमानन्दः कालजितखगवाहनः भक्तातिवत्सलो व्यक्तः सुव्यक्तः सुलभः शुचिः लोकैकनायकः सर्व शरणागतवत्सलः धीरोधरश्च सर्वज्ञो भीमो भीमपराक्रमः देवप्रियोऽनुतः पूज्यो भवहृतपरमेश्वरः श्रीवत्सवक्षः श्रीवासो विभुः सङ्कर्षणः प्रभुः त्रिविक्रमस्त्रिलोकात्मा कामः सर्वेश्वरेश्वरः विश्वम्भरस्थिराभश्च अच्युतः पुरुषोत्तमः अधोक्षजोक्षयः सेव्यो वनमाली प्रकम्पनः गुरुर्लोकगुरसृष्टा परञ्ज्योतिः परायणः ज्वालाहो बिलमालोल क्रोडाकारञ्जभार्गवः योगनन्दश्चत्रवटः पावनो नवमूर्तयः श्रीनृसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेव उपेन्द्रश्चाग्निलोचनः रौद्रशौरिर्महावीरः सुविक्रमपराक्रमः हरिकोलाहलश्चक्री विजयश्चाययोऽव्ययः दैत्यान्तकः परब्रह्मा प्यघोरो घोरविक्रमः ज्वालामुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्ष्यः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादष्ट्रायुधः प्राज्ञो हिरण्यकनिषूदनः चण्डकोऽपि सुरारिघ्नः सदार्तिघ्नः सदाशिवः गुणभद्रो महाभद्रो बलभद्र सुभद्रकः करालो विकरालश्च गतायुः सर्वकर्त्रिकः भैरवाणम्बरो दिव्यश्चगम्यः सर्वशत्रुजितः अमोघास्त्रशस्त्रधरः सव्यजूटः सुरेश्वरः सहस्रबाहुरवज्रनखः सर्वसिद्धिर्जनार्दनः अनन्तो भगवान् स्थूलश्चगम्यश्च परावरः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविधारणः अव्ययः परमानन्दः कालजितखगवाहनः भक्तातिवत्सलो व्यक्तः सुव्यक्तः सुलभः शुचिः
लोकैकनायकः सर्व शरणागतवत्सलः धीरोधरश्च सर्वज्ञो भीमो भीमपराक्रमः देवप्रियोऽनुतः पूज्यो भवहृतपरमेश्वरः श्रीवत्सवक्षः श्रीवासो विभुः सङ्कर्षणः प्रभुः त्रिविक्रमस्त्रिलोकात्मा कामः सर्वेश्वरेश्वरः विश्वम्भरस्थिराभश्च अच्युतः पुरुषोत्तमः अधोक्षजोक्षयः सेव्यो वनमाली प्रकम्पनः गुरुर्लोकगुरसृष्टा परञ्ज्योतिः परायणः ज्वालाहो बिलमालोल क्रोडाकारञ्जभार्गवः योगानन्दश्चत्रवटः पावनो नवमूर्तयः श्रीनृसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेव उपेन्द्रश्चाग्निलोचनः रौद्रशौरिर्महावीरः सुविक्रमपराक्रमः हरिकोलाहलश्चक्री विजयश्चाययोऽव्ययः दैत्यान्तकः परब्रह्मा प्यघोरो घोरविक्रमः ज्वालामुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्ष्यः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादष्ट्रायुधः प्राज्ञो हिरण्यकनिषूदनः चण्डकोऽपि सुरारिघ्नः सदार्तिघ्नः सदाशिवः गुणभद्रो महाभद्रो बलभद्र सुभद्रकः करालो विकरालश्च गतायुः सर्वकर्त्रिकः भैरवाणम्बरो दिव्यश्चगम्यः सर्वशत्रुजितः अमोघास्त्रशस्त्रधरः सव्यजूटः सुरेश्वरः सहस्रबाहुरवज्रनखः सर्वसिद्धिर्जनार्दनः अनन्तो भगवान् स्थूलश्चगम्यश्च परावरः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविधारणः अव्ययः परमानन्दः कालजितखगवाहनः भक्तातिवत्सलो व्यक्तः सुव्यक्तः सुलभः शुचिः लोकैकनायकः सर्व शरणागतवत्सलः धीरोधरश्च सर्वज्ञो भीमो भीमपराक्रमः देवप्रियोऽनुतः पूज्यो भवहृतपरमेश्वरः श्रीवत्सवक्षः श्रीवासो विभुः सङ्कर्षणः प्रभुः त्रिविक्रमस्त्रिलोकात्मा कामः सर्वेश्वरेश्वरः विश्वम्भरस्थिराभश्च अच्युतः पुरुषोत्तमः अधोक्षजोक्षयः सेव्यो वनमाली प्रकम्पनः गुरुर्लोकगुरसृष्टा परञ्ज्योतिः परायणः ज्वालाहो बिलमालोल क्रोडाकारञ्जभार्गवः योगानन्दश्चत्रवटः पावनो नवमूर्तयः श्रीनृसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेव उपेन्द्रश्चाग्निलोचनः रौद्रशौरिर्महावीरः सुविक्रमपराक्रमः हरिकोलाहलश्चक्री विजयश्चाययोऽव्ययः दैत्यान्तकः परब्रह्मा प्यघोरो घोरविक्रमः ज्वालामुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्ष्यः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादष्ट्रायुधः प्राज्ञो हिरण्यकनिषूदनः चण्डकोऽपि सुरारिघ्नः सदार्तिघ्नः सदाशिवः गुणभद्रो महाभद्रो बलभद्र सुभद्रकः करालो विकरालश्च
गतायुः सर्वकर्त्रिकः भैरवाणम्बरो दिव्याश्चगम्यः सर्वशत्रुजितः अमोघास्त्रशस्त्रधरः सव्यजूटः सुरेश्वरः सहस्रबाहुरवज्रनखः सर्वसिद्धिर्जनार्दनः अनन्तो भगवान् स्थूलश्चगम्यश्च परावरः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविधारणः अव्ययः परमानन्दः कालजितखगवाहनः भक्तातिवत्सलो व्यक्तः सुव्यक्तः सुलभः शुचिः लोकैकनायकः सर्व शरणागतवत्सलः धीरोधरश्च सर्वज्ञो भीमो भीमपराक्रमः देवप्रियोऽनुतः पूज्यो भवहृतपरमेश्वरः श्रीवत्सवक्षः श्रीवासो विभुः सङ्कर्षणः प्रभुः त्रिविक्रमस्त्रिलोकात्मा कामः सर्वेश्वरेश्वरः विश्वम्भरस्थिराभश्च अच्युतः पुरुषोत्तमः अधोक्षजोक्षयः सेव्यो वनमाली प्रकम्पनः गुरुर्लोकगुरसृष्टा परञ्ज्योतिः परायणः ज्वालाहो बिलमालोल क्रोडाकारञ्जभार्गवः योगनन्दश्चत्रवटः पावनो नवमूर्तयः श्रीनृसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेव उपेन्द्रश्चाग्निलोचनः रौद्रशौरिर्महावीरः सुविक्रमपराक्रमः हरिकोलाहलश्चक्री विजयश्चाययोज्ययः दैत्यान्तकः परब्रह्मा प्यघोरो घोरविक्रमः ज्वालामुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्ष्यः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादष्ट्रायुधः प्राज्ञो हिरण्यकनिषूदनः चण्डकोऽपि सुरारिघ्नः सदार्तिघ्नः सदाशिवः गुणभद्रो महाभद्रो बलभद्र सुभद्रकः करालो विकरालश्च गतायुः सर्वकर्त्रिकः भैरवाणम्बरो दिव्याश्चगम्यः सर्वशत्रुजितः अमोघास्त्रशस्त्रधरः सव्यजूटः सुरेश्वरः सहस्रबाहुरवज्रनखः सर्वसिद्धिर्जनार्दनः अनन्तो भगवान् स्थूलश्चगम्यश्च परावरः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविधारणः अव्ययः परमानन्दः कालजितखगवाहनः भक्तातिवत्सलो व्यक्तः सुव्यक्तः सुलभः शुचिः लोकैकनायकः सर्व शरणागतवत्सलः धीरोधरश्च सर्वज्ञो भीमो भीमपराक्रमः देवप्रियोऽनुतः पूज्यो भवहृतपरमेश्वरः श्रीवत्सवक्षः श्रीवासो विभुः सङ्कर्षणः प्रभुः त्रिविक्रमस्त्रिलोकात्मा कामः सर्वेश्वरेश्वरः विश्वम्भरस्थिराभश्च अच्युतः पुरुषोत्तमः अधोक्षजोक्षयः सेव्यो वनमाली प्रकम्पनः गुरुर्लोकगुरसृष्टा परञ्ज्योतिः परायणः ज्वालाहो बिलमालोल क्रोडाकारञ्जभार्गवः योगनन्दश्चत्रवटः पावनो नवमूर्तयः श्रीनृसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेव उपेन्द्रश्चाग्निलोचनः रौद्रशौरिर्महावीरः सुविक्रमपराक्रमः हरिकोलाहलश्चक्री
विजयश्चायजोऽव्ययः दैत्यान्तकः परब्रह्मा प्यघोरो घोरविक्रमः ज्वालामुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्ष्यः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादष्ट्रायुधः प्राज्ञो हिरण्यकनिषूदनः चण्डकोऽपि सुरारिघ्नः सदार्तिघ्नः सदाशिवः गुणभद्रो महाभद्रो बलभद्र सुभद्रकः करालो विकरालश्च गतायुः सर्वकर्त्रिकः भैरवाणम्बरो दिव्याश्चगम्यः सर्वशत्रुजितः अमोघास्त्रशस्त्रधरः सव्यजूटः सुरेश्वरः सहस्रबाहुरवज्रनखः सर्वसिद्धिर्जनार्दनः अनन्तो भगवान् स्थूलश्चगम्यश्च परावरः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविधारणः अव्ययः परमानन्दः कालजितखगवाहनः भक्तातिवत्सलो व्यक्तः सुव्यक्तः सुलभः शुचिः लोकैकनायकः सर्व शरणागतवत्सलः धीरोधरश्च सर्वज्ञो भीमो भीमपराक्रमः देवप्रियोऽनुतः पूज्यो भवहृतपरमेश्वरः श्रीवत्सवक्षः श्रीवासो विभुः सङ्कर्षणः प्रभुः त्रिविक्रमस्त्रिलोकात्मा कामः सर्वेश्वरेश्वरः विश्वम्भरस्थिराभश्च अच्युतः पुरुषोत्तमः अधोक्षजोक्षयः सेव्यो वनमाली प्रकम्पनः गुरुर्लोकगुरसृष्टा परञ्ज्योतिः परायणः ज्वालाहो बिलमालोल क्रोडाकारञ्जभार्गवः योगनन्दश्चत्रवटः पावनो नवमूर्तयः श्रीनृसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेव उपेन्द्रश्चाग्निलोचनः रौद्रशौरिर्महावीरः सुविक्रमपराक्रमः हरिकोलाहलश्चक्री विजयश्चायजोऽव्ययः दैत्यान्तकः परब्रह्मा प्यघोरो घोरविक्रमः ज्वालामुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्ष्यः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादष्ट्रायुधः प्राज्ञो हिरण्यकनिषूदनः चण्डकोऽपि सुरारिघ्नः सदार्तिघ्नः सदाशिवः गुणभद्रो महाभद्रो बलभद्र सुभद्रकः करालो विकरालश्च गतायुः सर्वकर्त्रिकः भैरवाणम्बरो दिव्याश्चगम्यः सर्वशत्रुजितः अमोघास्त्रशस्त्रधरः सव्यजूटः सुरेश्वरः सहस्रबाहुरवज्रनखः सर्वसिद्धिर्जनार्दनः अनन्तो भगवान् स्थूलश्चगम्यश्च परावरः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविधारणः अव्ययः परमानन्दः कालजितखगवाहनः भक्तातिवत्सलो व्यक्तः सुव्यक्तः सुलभः शुचिः लोकैकनायकः सर्व शरणागतवत्सलः धीरोधरश्च सर्वज्ञो भीमो भीमपराक्रमः देवप्रियोऽनुतः पूज्यो भवहृतपरमेश्वरः श्रीवत्सवक्षः श्रीवासो विभुः सङ्कर्षणः प्रभुः त्रिविक्रमस्त्रिलोकात्मा कामः सर्वेश्वरेश्वरः विश्वम्भरस्थिराभश्च अच्युतः पुरुषोत्तमः
अधोक्षजोक्षयसेव्यो वनमाली प्रकम्पनः गुरुर्लोकगुरसृष्टा परञ्ज्योतिः परायणः ज्वालाहो बिलमालोल क्रोडाकारञ्जभार्गवः योगनन्दश्चत्रवटः पावनो नवमूर्तयः श्रीनृसिंहो महासिंहो दिव्यसिंहो महाबलः उग्रसिंहो महादेव उपेन्द्रश्चाग्निलोचनः रौद्रशौरिर्महावीरः सुविक्रमपराक्रमः हरिकोलाहलश्चक्री विजयश्चाययोऽव्ययः दैत्यान्तकः परब्रह्मा प्यघोरो घोरविक्रमः ज्वालामुखो ज्वालमाली महाज्वालो महाप्रभुः निटिलाक्ष्यः सहस्राक्षो दुर्निरीक्ष्यः प्रतापनः महादष्ट्रायुधः प्राज्ञो हिरण्यकनिषूदनः चण्डकोऽपि सुरारिघ्नः सदार्तिघ्नः सदाशिवः गुणभद्रो महाभद्रो बलभद्र सुभद्रकः करालो विकरालश्च गतायुः सर्वकर्त्रिकः भैरवाणम्बरो दिव्यश्चगम्यः सर्वशत्रुजितः अमोघास्त्रशस्त्रधरः सव्यजूटः सुरेश्वरः सहस्रबाहुरवज्रनखः सर्वसिद्धिर्जनार्दनः अनन्तो भगवान् स्थूलश्चगम्यश्च परावरः सर्वमन्त्रैकरूपश्च सर्वयन्त्रविधारणः अव्ययः परमानन्दः कालजितखगवाहनः भक्तातिवत्सलो व्यक्तः सुव्यक्तः सुलभः शुचिः लोकैकनायकः सर्व शरणागतवत्सलः धीरोधरश्च सर्वज्ञो भीमो भीमपराक्रमः देवप्रियोऽनुतः पूज्यो भवहृतपरमेश्वरः श्रीवत्सवक्षः श्रीवासो विभुः सङ्कर्षणः प्रभुः त्रिविक्रमस्त्रिलोकात्मा कामः सर्वेश्वरेश्वरः विश्वम्भरस्थिराभश्च अच्युतः पुरुषोत्तमः अधोक्षजोक्षयसेव्यो वनमाली प्रकम्पनः गुरुर्लोकगुरसृष्टा परञ्ज्योतिः परायणः ज्वालाहो बिलमालोल क्रोडाकारञ्जभार्गवः योगनन्दश्चत्रवटः पावनो नवमूर्तयः।